कमनीय किशोरमूर्तिं पूर्तिं मनोरथ भवं भज जानकीशम् पूर्तिं मनोरथ भवं भज जानकीशम् वन्दे विदेहतनया पदपुण्डरीकं कैशोरसौरभसमाहृतयोगिचित्तं हन्तुं त्रितापमनुषं मुनिहंससेव्यं सन्मानशालिपरिपीतपरागपुञ्जम्। अस्तु, धन्यवादाः। इदानीं आनन्दम् साक्षात् आचार्यान् अभिवाद्य अहं तान् अनुरुद्धे यद अद्यत्य पाठक्रमे यो युष्माकं क्रमः तदाश्रित्य व्याख्यानेन अस्मान् अनुगृह्णन्तु आचार्याः वेङ्कटरमण महोदयाः। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। श्रीकृष्णाय नमः। श्रीगुरुभ्यो नमः। समुपस्थितान् राजधर महोदयान् अन्याश्च विदुषः सर्वांश्च प्रतिभागिनः प्रणम्य ह्यस्तन विचारम् अत्यन्तं संक्षेपेण अनूद्य अद्यतन विचारं प्रतिगच्छामि। ह्यः व्यापारो भावना सैवोत्पादना सैव च क्रिया इति कारिका अस्माभिरारब्धा। सा कारिका एतावतापि न समाप्ता वर्तते। न समाप्ता इत्युक्ते समाप्तप्रायैव, किन्तु उत्तरार्धस्य अन्यया रीत्या अवतरणं कौण्डभट्टः कुर्वन्नस्ति। तद्वितीयरीत्या अवतरणभागः अस्माभिः द्रष्टव्यो वर्तते। तद् अद्यतनविचारः। ततः प्राक् ह्यः किं जातमिति चेत्, प्राभाकराः कथयन्ति पचति पक्ष्यति इत्यादि लडादिस्थले भावना सर्वथा अवाच्या भवति इति प्राभाकराणां मतं। नैयायिकाः भावना तु वाच्या भवति, किन्तु कृतिरूपभावनैव वाच्या भवति। शरीरचेष्टारूपव्यापारः यः वर्तते स तु सर्वथा न वाच्यः इति नैयायिकानां मतम्। उभयोः मतम् एकया कारिकया। पूर्वार्धेन नैयायिकानां मतम्, उत्तरार्धेन मीमांसकानां च मतं तिरस्कृतं तया कारिकया। व्यापारो भावना सैवोत्पादना सैव च क्रिया इत्यनेन किम् अभिप्रेतमित्युक्ते, पचतीति शब्दस्य पाकानुकूलो व्यापारः, पाकानुकूला भावना, पाकानुकूला उत्पादना, पाकानुकूला क्रिया इत्यादि विवरणदर्शनात् विवरण विव्रियमाणयोश्च समानार्थकत्वनियमेन पाकानुकूल व्यापार इति विवरणदर्शनात् अवश्यं पचतीति वाक्यात् शरीरगत चेष्टारूप व्यापारोऽपि प्रतीयते इति अभ्युपगन्तव्यम्। तस्मात् न्यायमतं तिरस्कृतं भवति। मध्ये नैयायिकः लक्षणया अहं प्रतीतिम् उपपादयामि इत्यादि रीत्या अवान्तर प्रश्नान् उत्थापितवान्। ते च प्रश्नाः कौण्डभट्टेन समाहिताः। आहत्य सारस्तु पूर्वार्धेन एवं न्यायमतं तिरस्कृतम्। उत्तरार्धेन भावना सर्वथा अवाच्या इति वदतां प्राभाकराणां मते त्रिक्रीधातोः यः अर्थः प्रतीयते यत्नरूपार्थः सः किं रूप स्यात्। यतः भावना तो सर्वथा अप्रतीयते नोच्यते इति वदतस्तव मते प्रतीयमान यत्नस्य केवलं फलरूपत्वं वक्तव्यं भवति। तर्हि फलस्थाने अयं यत्नो वर्तते। तथा चेत् स्वार्थ
व्यापार व्यधिकरण फलवाचित्व रूप सकर्मकत्वं तस्य न स्यात्, तस्य अकर्मकतापत्तिः स्यात् इति। क्रियोकर्मकतापत्तेः न हि यत्नोऽर्थ इष्यते इत्युक्ते यत्नमात्रं फलस्थाने यत्नः अर्थः नेष्यते, इष्यते किन्तु फलसहित यत्नरूपार्थकत्वम् इष्यते, केवलं फलस्थाने यत्नरूपार्थः नेष्यते इति कारणतः प्राभाकरमतमपि निरस्तं भवति इति ह्यस्तनपाठस्य सारः आसीत्। इदानीं कौण्डभट्टः उत्तरार्धम् अन्यया रीत्या अवतारयति अथवा इत्यारभ्य। कः किमर्थम् एवम् अन्यया रीत्या अवतारयति इति चेत् पश्यन्तु, प्राभाकराणां मते पचति इत्यादि स्थले भावना नोच्यते इति अस्ति, तन्मतं निरसनीयम्। तत् पूर्वार्धेनैव न्यायमतमपि निरस्तं भवति, प्राभाकरमतमपि निरस्तं भवति। यतः पूर्वार्धे व्यापारो भावना सैवोत्पादना सैव च क्रिया इति यः भागः वर्तते तत् पचतीत्यस्य विवरणात्मकः भागः इति अस्माभिर्व्याख्यातमस्ति। पाकानुकूलो व्यापारः, पाकानुकूला भावना, पाकानुकूला क्रिया इत्यादि रीत्या। एवञ्च पचतीत्यस्य पाकानुकूलो व्यापारः इति विवरणबलात् पचतीत्यस्मात् शरीरगत व्यापारः प्रतीयते इति स्वीक्रियते चेत् तर्हि तुल्यन्यायेन पचतीति वाक्यस्य पाकानुकूल भावना इत्यपि विवरणदर्शनात् तर्हि तद्बलेनैव पचतीति लडाभ्यन्तस्थले भावनारूपार्थः प्रतीयते इति स्वयं सिद्धमस्ति। एवञ्च एकेनैव अर्थेन मीमांसकमतमपि निरस्तं न्यायमतमपि निरस्तमिति कारणतः पुनः उत्तरार्धभागः यः वर्तते सः प्राभाकरमत निराकरणपरतया न व्याख्यातव्यः, तथा चेत् अनौचित्यं स्यात् इति मत्वा अन्यया रीत्या तद्ग्रन्थम् अवतारयितुं प्रयतते। तत्र अन्योपि हेतुरस्ति, अयमेकः हेतुः। इदं मूलात् तथा स्पष्टी न भवति एतादृशकारणेन अन्यया रीत्या अवतरणं कृतमिति। अन्यः कः हेतुर्वर्तते तत्र? एकः हेतुः इदानीं मया उक्तः। किमिति? प्रथमार्धेनैव न्यायमतस्य मीमांसकमतस्य च निरस्तत्वात् उत्तरार्धः पुनः मीमांसकमत निराकरणपरतया न नेतव्यः इत्ययमेको हेतुः। द्वितीयः हेतुः कः इत्युक्ते व्यापारो भावना सैवोत्पादना सैव च क्रिया इति कारिकायाः अवतरणभागे अस्माभिः किमिति व्याख्यातं चेत् फलव्यापारयोर्धातुरिति ग्रन्थकृता प्रतिज्ञातं, किन्तु प्रतिज्ञातं प्रथमं प्रतिज्ञातमप्यमुमंशं परित्यज्य सूचीकटाः न्यायेन वाक्यार्थं निरूप्य इदानीं प्रतिज्ञातार्थं समर्थयितुमारभते इति अस्माभिः तत्र एषा कारिका अवतारिता अस्ति। एवं खलु? तर्हि फलव्यापारयोर्धातुरिति प्रतिज्ञातांशं समर्थयितुम् आरभ्य यदि व्यापारमात्रं धात्वर्थः इति निरूप्य तूष्णीं तिष्ठति चेत् तर्हि फलमपि धात्वर्थः इति कुतो न समर्थितम् इति प्रश्नः अवशिष्येत। तस्मात् एतावत्पर्यन्तं पूर्वार्धेन व्यापारः धात्वर्थः इति निरूप्य उत्तरार्धेन फलमपि धात्वर्थः इति निरूपयितुं प्रयतते इत्येवं रीत्यापि उत्तरार्धः अवतरणीयः इति सोऽपि दोषः निर्गच्छति द्वितीयव्याख्याने। तस्मात् अथवा इति द्वितीयरीत्या उत्तरार्धम् अवतारयति। तस्य अयमभिप्रायः नैयायिकाः फलं धात्वर्थः इति मन्यन्ते चेदपि केषुचित् धातुषु विशिष्य जानाति, इच्छति, करोति एतत् स्थलत्रये
एतेषां धातूनां फलम् अर्थो नास्ति अपितु ज्ञान यत्न इच्छारूप क्रियामात्रवाचित्वम् इति केषाञ्चन नैयायिकानाम् अभिप्रायो वर्तते। तस्मात् क्रियः अकर्मकतापत्तेः न हि यत्नोऽर्थ इष्यते। यदि क्रीधातोः तदुपलक्षणं जानातेः इच्छतेश्च फलम् अर्थः इति अस्वीकृत्य केवलं यत्नादिरूपक्रियामात्रवाचित्वस्वीकारे तर्हि स्वार्थ फलव्यधिकरणव्यापारवाचित्वम् इत्यादि सकर्मकत्वं तत्र नैव घटेत। स्वार्थफलव्यधिकरणव्यापारवाचित्वरूप सकर्मकत्वं तत्र नैव घटेत। तस्मात् सकर्मकत्वं तेषां न स्यात्। तदुक्तम् अन्यथा क्रियो अकर्मकतापत्तेः। क्रीधातुरकर्मकतापत्तिः स्यात् कदा यदि कैश्चन नैयायिकैः उक्तरीत्या फलस्य धात्ववाच्यत्वे क्री जानाति इच्छति इत्यादि धात्ववाच्यत्वे यद्यपि एतन्मते सर्वत्र फलं न वाच्यमिति नास्ति किन्तु विशिष्य जानाति करोति इच्छति इत्यादि स्थले एव फलस्य अवाच्यत्वं स्वीकृत्य केवलं यत्नादि क्रियामात्रवाचित्वं स्वीकुर्वन्ति। तन्मते स्वार्थ फलव्यधिकरण व्यापारवाचित्वरूप सकर्मकत्वलक्षणस्य असङ्गमात् एतेषाम् अकर्मकतापत्तिः स्यात्। तस्मात् न हि यत्नोऽर्थ इष्यते। न हि यत्नोऽर्थ इष्यते। पश्यन्तु ग्रन्थस्य यदा अस्माभिः सम्यक् अवगमो भवति तदा तस्य व्याख्याने एव किञ्चित् आनन्दकश्चः आनन्दः अनुभूयते। पूर्वं नाम एतावत् पर्यन्तम् उत्तरार्धभागः कथं व्याख्यातः इत्युक्ते मीमांसकमतनिराकरणपरतया व्याख्यातः। तदा न हि यत्नोऽर्थ इष्यते इत्यस्य किमुक्तं मीमांसकैः भावना अवाच्य तस्मात् क्रीधातुना प्रतीयमान यत्नः फलरूपः इति उक्तत्वात् अस्माभिः न हि यत्नोऽर्थ इष्यते इति पङ्क्तेः कथं व्याख्या कृता फलस्थानीयत्वेन यत्नरूपार्थः नेष्यते इति व्याख्यातः। इदानीं न्यायमते कथमस्ति यत्नः अर्थः इति तैरपि स्वीक्रियते किन्तु फलं नार्थः इति स्वीक्रियते। तर्हि यत्नरूपार्थः यः वर्तते प्रतीयमानः तस्य कः अभिप्रायः इत्युक्ते केवलं व्यापारस्थाने यत्नरूपार्थः इष्यते। अतः न हि यत्नोऽर्थ इष्यते इत्यस्य कथं व्याख्या कर्तव्या इत्युक्ते न हि यत्नमात्रमर्थः अपितु फलसहितयत्नमर्थः इत्येवं रीत्या वक्तव्यम्। पूर्वोक्तवत् अत्रापि न हि यत्नोऽर्थ इष्यते इत्युक्ते फलस्थानीय यत्नः अर्थः इति नेष्यते इति न व्याख्यातव्यम्। यतः एतैः फलम् अवाच्यं क्रीधातोः इति स्वीकारात् फलस्थाने यत्नः अर्थः नेष्यते इति वक्तुं न शक्यते। किन्तु यत्नमात्रम् अर्थः इति नेष्यते किं कर्तव्यं फलसहित यत्नरूपार्थ इति अवश्यम् अभ्युपेयम्। नो चेत् क्रियः अकर्मकतापत्तिः स्यात् इति दोषः दीयते। एवं रीत्यापि उत्तरार्धस्य अस्माभिः व्याख्या कर्तुं शक्यते। अत्र नैयायिकः कञ्चन प्रश्नम् उत्थापयति। अयि भोः क्रीधातोः यत्नमात्रमर्थः इत्येव भवतु तावता का क्षतिः भवताम् स्वार्थफलव्यधिकरणव्यापारवाचित्वरूप सकर्मकत्वं न स्यात् इति खलु भवताम् आपत्तिः। मास्तु। इदानीं गङ्गायां घोषः इति यदा वयं प्रयुज्महे तत्र वस्तुतः घोषः कुत्र वर्तते तीरे तु वर्तते। तथापि लक्षणया वृत्त्या अस्माभिः तीररूपार्थे गङ्गाशब्दं अस्माभिः गङ्गाशब्दः प्रयुज्यते।
किमर्थमेवं प्रयोगः इति चेत् अस्माभिः किं तद् भाक्तः प्रयोगः, लाक्षणिकः प्रयोगः, गौणः प्रयोगः, मुख्यार्थं परित्यज्य भाक्तार्थमादाय गौणार्थमादाय अयं भाक्तः कश्चन प्रयोगः इत्युच्यते खलु। तद्वत् वस्तुस्थित्या गङ्गायां घोषस्य अभावेपि यथा लक्षणावृत्त्या गङ्गायां घोष इति व्यवहारः क्रियते तद्वत् वस्तुतः क्रीधातोः यत्नमात्रमेव अर्थश्चेदपि स्वार्थफलविधिकरणव्यापारवाचित्वरूपसकर्मकत्वम् उपपादयितुं न शक्तं चेदपि सकर्मक इति व्यवहारस्तु भाक्तः। यथा तत्र गंगायां वस्तुतः घोषस्य सत्वम् असंभवं चेदपि भाक्तं व्यवहारमादाय गंगायां घोषिते व्यवहारः क्रियते, तुल्यया रीत्या अत्रापि अस्माभिः वस्तुतः क्रीधातोः सकर्मकत्वम् उपपादयितुं न शक्तं चेदपि क्रीधातुः सकर्मकः इति व्यवहारमाप्तं। तत् क्रीधातुः सकर्मकः इति व्यवहारमाप्तं, स च व्यवहारः भाक्तः इति अस्माभिरुपपादयितुं शक्यते। काक्षितिरस्माकम् इति नैयायिकः पृच्छति। अत्यन्तम् आचार्याः, तादृशस्य भाक्तस्य प्रयोगस्य किञ्चित् प्रयोजनम् अभ्युपेयं भवति। तथाविध लाक्षणिकस्य प्रयोगस्य नैयायिकाः किं प्रयोजनं ददति इति जिज्ञासते। अरे प्रथमं तावत् यत् प्रकरणं प्रचलत् तत् पूर्णं स्यात्, तदनन्तरं भाक्तस्य यथा गङ्गायां घोषः इत्यस्य लाक्षणिकप्रयोगस्य किञ्चित् प्रयोजनं भवति, तत् प्रयोजनमेव अवलम्ब्य तादृशप्रयोगः क्रियते। यत्र कुत्रापि भक्तः प्रयोगः कर्तुं न शक्यते, तो यत्र क्रियधातोः सकर्मक इति भक्तः प्रयोगः यत् क्रियते नैयायिकैः, तत्र किं प्रयोजनं तादृशप्रयोगे? न इदानीं पश्यन्तु, लक्षणा द्विधा भवति, प्रयोजनवल्लक्षणा निरूढलक्षणा इति। तत्र निरूढलक्षणायां प्रयोजनप्रश्नः नैव उदेति। अस्तु, निरूढलक्षणः अस्ति चेत् वरं इदानीं क्रीधातोः स्वार्थफलव्यधिकरणव्यापारवाचित्वरूपसकर्मकत्वं तु नैव सङ्गच्छते। अवश्यं। तथापि लोके सकर्मक इति व्यवहारस्तु वर्तते, एवं खलु। इदम् एतादृशव्यवहार उत्पादनमेव अत्र लक्षणायाः प्रयोजनं तावदेव। लोकसिद्धव्यवहारं तु अपलपितुं तु न शक्नुमः खलु। अवश्यं। भवता सकर्मकत्वं नाम एतादृशमिति स्वीकारात् तादृशं च सकर्मकत्वं स्वरसतः क्रीधातौ नागतः इति कारणतः, नागच्छति इति कारणतः अयं व्यवहारः भाक्तः लाक्षणिकः इति उच्यते तावदेव। सर्वत्र लक्षणायाः प्रयोजनम् अवश्यं देयम् इति नास्ति। लोकेपि अस्माभिः यः सब्जी विक्रीणाति तस्य आह्वानसन्दर्भे ए सब्जी इधर आओ इति व्यवहारं कुर्मः। सब्जी स्वामिनं प्रति सब्जी इति व्यवहारः वस्तुतः लाक्षणिकः, किन्तु तत्र किं प्रयोजनम् उद्दिश्य इत्युक्ते तथा तत्र प्रयोजनं किमपि नास्ति, व्यवहारः तथा आगतः। तत् स्वामिनं प्रति तच्छब्दव्यवहारः लोके आगतः, तत् लाक्षणिकः इत्यस्माभिरुच्यते। तद्वत् प्रकृते सकर्मकत्वधर्मः वस्तुतः उपपादयितुं न शक्यते, किन्तु व्यवहारस्तु वर्तते। तस्मात् भाक्तः अयं व्यवहारः इति व्यवहार उपपादनमेव अत्र प्रयोजनम्, अन्यादृशप्रयोजनचिन्ता न कर्तव्या इति मे मतिः। अस्तु, इदानीं तादृशप्रश्नस्य उत्तरम् अत्यन्तं सुन्दरतया अयं समादधाति वैयाकरणः। भो सत्यं गङ्गायां घोषः इति केवलं प्रयोग उपपादनमात्रं कर्तव्यं चेत् भाक्तः अयं व्यवहारः इति आदाय अस्माभिः तत्र समाधातुं शक्यते। गङ्गायां घोषः, गङ्गायां घोषस्य सत्वं नास्ति, तथापि प्रयोगः कथं? भाक्तः प्रयोगः। समीचीनं, प्रयोगस्य उपपादनमात्रं कर्तव्यं खलु, स्वीकुर्मः। तद्वत् क्रीधातोः सकर्मकत्वं वस्तुतः नास्ति, किन्तु
सकर्मकः इति व्यवहारः कथं भाक्तोऽयं व्यवहारः इति चेत् केवलं क्रीधातुः सकर्मकः इति व्यवहारमात्रमुपपादनीयं चेदयं भाक्तः व्यवहारः इति स्वीकृत्य उपपादने अस्माकं क्षतिर्नास्ति यथा गङ्गायां घोषेत्यत्र कृतमस्ति। तत्रापि यदि केवलं व्यवहारोपपादनमात्रं तात्पर्यं चेत् कुर्मः, किन्तु गङ्गायां घोष इति प्रयोगे गङ्गाशब्दः भाक्तलक्षणया वृत्त्या तीरपरः इति स्वीकृत्य तादृशतीरे तावदस्माभिः स्नानं तु कर्तुं न शक्यते खलु। भाक्तः प्रयोग गङ्गाशब्दः तीरं बोधयति इति कारणतः तीरं गत्वा तु स्नातुं न शक्नुमः, तीरे तु स्नानं न सम्भवति, नद्यां प्रवेशः अपेक्षते। तद्वत् व्यवहारः भवद्भिः कथञ्चित् उपपाद्यताम्, किन्तु वस्तुस्थित्या कार्यकरणं तावत् नैव सम्भवति। अस्माभिः क्रीधातोः सकर्मकत्वव्यवहारेण केवल व्यवहार उपपादनमात्रं नापेक्षते, अपि तु सकर्मकत्वात् कर्मणि लकारादिकं कर्तव्यं। सकर्मकादेव धातुः कर्मणि लकारः उपपद्यते, क्रियते इत्यादि प्रयोगाः साधनीयाः। क्रीधातुः सकर्मकः, सकर्मक इति व्यवहारस्तु लक्षणया उपपाद्यतां नाम, किन्तु वस्तुस्थित्या सकर्मकत्वे सत्येव तत्र लकारः कर्तुं शक्यते, अन्यथा तु नास्ति इति कारणतः अवश्यं सकर्मकत्वं तत्र व्यवहर्तव्यं, सकर्मकत्वं साधनीयमेव। यथा गङ्गायां घोष इत्यत्र तीररूपार्थे गङ्गाशब्दप्रयोगमात्रेण तीरमेव गङ्गा इति मत्वा तत्र स्नानं कर्तुं नैव शक्यते, तद्वत् क्रीधातुः सकर्मकः इति लक्षणया व्यवहार उपपादन मात्रेण वस्तुस्थित्या सकर्मकत्वं विना तत्र कर्मणि लकारः नोत्पद्येत। तस्मात् वस्तुस्थित्यापि भवता सकर्मकत्वम् उपपादनीयं च फलरूपार्थं विना स्वार्थफलग्रहीकरण व्यापारवाचित्वरूप सकर्मकत्वं तत्र नैव उपपादयितुं शक्यते। अतः फलमात्रं यत्नमात्रमर्थः इति नैयायिकोक्तरीत्या न मन्तव्यं, फलमपि धात्वर्थ इति मन्तव्यमेव इति उत्तरार्धं फलव्यापारयोर्धातुरिति यत् प्रतिज्ञातमस्ति तत्र व्यापारः धात्वर्थः इति निरूपणे पूर्वार्धः, फलमपि धात्वर्थः इति निरूपणे उत्तरार्धः इति व्याख्याय उत्तरत्र आगमिष्यति यत् या कारिका सापि कारिका धातोः फलम् अर्थः इति साधने तत्परा इत्येवं रीत्या अग्रे ग्रन्थं नयति। अग्रिमकारिकां वयं पश्यामः। तावदभ्यन्तरे एतावत्पर्यन्तं यज्जातं तस्याः पङ्क्तिं पठामः वयम्। अथवा इत्यारभ्य यतः विषयः स्पष्टः भवति इति कारणतः अहं पुनः पंक्तिशः व्याख्यां न करोमि, पंक्तिं पठामि। प्रायशः पंक्तिशः अर्थः यदि नावगम्येत तदा पृच्छन्तु। सारः उक्तः इति कृत्वा तत् प्रायशः पुनः संशयस्य बीजं न भवेदित्येव मन्ये। पश्यामि, तथापि पंक्तिं तु पठामि। अथवा व्यापारो भावनेत्यर्थेन व्यापारस्य वाच्यत्वं प्रसाद्य फलांशस्यापि तत्साधयं नैयायिकाभ्युपगतं जानाति करोत्यादेः केवल ज्ञानयत्नादि क्रियामात्रवाचित्वं दूषयति क्रिय इति। अयं भावः फलांशस्य अवाच्यत्वे व्यापार एव धात्वर्थः स्यात्, तथा च स्वार्थफल विधिकरण व्यापार वाचित्वादिरूप सकर्मकत्व उच्छेदापत्तिः। न च क्रियादौ सकर्मकत्व व्यवहारः भाक्त इति नैयायिकोक्तं युक्तं। कुतः व्यवहारस्य भाक्तत्वेपि व्यवहारः कथञ्चित् उपपादयितुं शक्यते कर्मणि लकारासम्भवात्। कर्मार्थे लकारः साधनीयश्चेत् केवलं लक्षणया व्यवहार उपपादनमात्रेण नैव सम्भवति। यथा दृष्टान्तं ददाति। न हि तीरपदस्य गङ्गायां भाक्तत्वेपि, क्षन्तव्यं मया
किञ्चित् व्यत्यस्य उक्तं गङ्गायां घोष इत्यत्र गङ्गापदं तीररूपार्थबोधकम् इति उक्तं तथा नास्ति दृष्टान्तः तीरं तीरे मीनः इत्यस्ति चेत् तीरे मीनः इत्यस्ति चेत् तीरपदं लक्षणया गङ्गां बोधयति चेत् तावन्मात्रेण तीरे स्नातुं न शक्यते इत्यर्थः तथा दृष्टान्तः नियो भवति पूर्वं मया किञ्चित् अन्यथा व्याख्यातं न हि तीरपदस्य गङ्गायां भाक्तत्वेपि तेन स्नानादि कर्तुं शक्यम् अतः क्रीधातोः सकर्मक इति पदं भाक्तं चेदपि भाक्तं व्यवहारमादाय वस्तुस्थित्या कार्याणि नैव जायन्ते तस्मात् न हि यत्नोऽर्थ इष्यते इत्युक्ते पूर्वं फलस्थाने यत्नरूपार्थः निश्यते इति व्याख्या कृता इदानीं कथं व्याख्या क्रियते न हि यत्नोऽर्थ इष्यते इत्युक्ते न हि यत्नमात्रम् इष्यते किन्तु फलसहित यत्नरूपार्थः स्वीकर्तव्यो भवति इति अनेन एषा कारिका समाप्ता भवति। आचार्य तत्र प्रथमे व्याख्याने का क्षति यदि तत्र तीरपदं भाक्तत्वेन तत्र गंगा अर्थः स्वीक्रियते अस्माभिः तत्र यथा तत्र स्नानं न कर्तुं यथा पूर्वं भवद्भिः व्याख्यातं तथा व्याख्याने का क्षति तत्रापि भाक्तत्वम् अस्तु गङ्गापदस्य न तथा न तत्र किं क्षतिर्नाम गंगापदं प्रवाहं बोधयति लक्षणया तीरं बोधयति किन्तु वस्तुतः गंगा इति पदस्य सामर्थ्यं तु प्रवाहबोधने एव खलु तस्मात् गंगायां स्नातुं तु शक्नुमः किन्तु अस्माभिः दृष्टान्तः कथम् अपेक्षितः इत्युक्ते यत् स्नानयोग्यं नास्ति तत् लक्षणया स्नानयोग्यमर्थं बोधयति चेत् तावन्मात्रेण तत्र स्नातुं न शक्यते इति एवं रीत्या अर्थः नेतव्यो भवति। यत्र घोषस्य अपेक्षा अस्ति लक्षणया तीरं बोधयति चेदपि यत्र घोषः अपेक्षितः अस्ति स च तीर एव वर्तते अत्रैव तत्र तीरप्रयोगे तत्र गङ्गापदस्य प्रयोगः एतावता गंगा तटे घोष इत्यस्मिन् अर्थे वाच्ये तटशब्दस्य तत्र भाक्तत्वं गंगायां स्यान्नाम तत्र स्नानादिकं न भवति व्याख्यातुं शक्यते इति मन्ये तीरं केवलं गङ्गापदबोध्यमिति कारणमात्रेण तत्र स्नातुं कर्तुं न शक्यते तथापि वक्तुं शक्यते किन्तु मूले अत्यन्तं सङ्गतं भाति यतोहि गंगा तीरमिति पदं वस्तुतः स्नानयोग्यवाचकं न लक्षणया स्नानयोग्यार्थं बोधयति चेदपि तावन्मात्रेण तत्र गत्वा अस्माभिः स्नातुं न शक्यते इति इदं स्वरतः सङ्गच्छते मया उक्तरीत्यापि कथञ्चित् उपपादयितुं शक्यते क्षेत्र नास्ति अस्तु अस्तु न हि यत्नोऽर्थ इष्यते इति प्रतिज्ञातं खलु तर्हि झटिति श्रोतुः आकाङ्क्षा जायते न हि यत्नोऽर्थ इष्यते चेत् तर्हि कः अर्थः यष्टव्यः इति शङ्का तु जायते तस्मात् तां शङ्कां निवारयति किन्तूत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव किन्तूत्पादनमेव किन्तु न हि यत्नोऽर्थ इष्यते किन्तु किम् उत्पादनमेव उत्पत्त्यनुकूल यत्नरूपार्थः फलसहित यत्नरूपार्थ एव वक्तव्यम् अतः कर्मवत्स्याद्यगाद्यपि एवं तस्य धातोः फलसहित उत्पत्तिसहित यत्नरूपार्थवाचकत्व स्वीकारे न केवलम् अकर्मकतापप्तिरिति दोषापहरणं भवति अपितु अन्योपि लाभः कश्चन वर्तते अतः नाम धातोः क्रीधातोः फलसहित यत्नरूपार्थ स्वीकारादेव कर्मवत्स्याद्यगाद्यपि अत्रापि अस्माकं परमगुरूणां पेरि सूर्यनारायणशास्त्रिणां महिमा वर्तते अत्र व्याख्यानेपि कर्मवत्स्याद्यगाद्यपि इत्यस्य
कर्मवत् कर्मणा तुल्यक्रिया इति सूत्रेण यगाद्यपि स्यादिति एवं रीत्या बहुभिः व्याख्या क्रियते। किन्तु स्याद्यगाद्यपि उत्पत्तिरूपयत्नस्वीकारात् कर्मवद्यगाद्यपि स्यात् इत्युक्ते कर्मवद्यगादपि अनयोः योजनं कथं कर्तुं शक्यते? तस्मात् एते विलक्षणया रीत्या एतद् ग्रन्थं व्याख्यान्ति, तस्य सयुक्तिकं समर्थनमपि कुर्वन्ति। किम् एते कथयन्ति? तत्र कर्मवद्यगाद्यपि स्यात् इति नार्थः, अपि तु कर्मवत् स्यात् इति एको भागः, यगाद्यपि स्यात् इत्यपरो भागः, एवं रीत्या व्याख्यातव्यम्। कुतः इदं वैलक्षण्यम् इत्युक्ते, यदि क्रीधातोः उत्पत्ति सहित यत्नार्थकत्व स्वीकारे तदा अत्र कः व्याख्या विशेषः वर्तते इति कथनात् अभिप्रायात् अहम् इदं प्रथमं कर्मकर्तरिप्रयोगं प्रथमं निरूपयामि। परह्यः पाठे वा ह्यस्तनपाठे वा मया उक्तम्, अतिष्ठिनति चाकु हात्कु काट्वेगा एतादृशप्रयोगाः अन्येषु कारकेषु कर्मणः वा करणस्य वा अन्येषां कारकाणां कर्तृत्वमारोप्य व्यवहारः क्रियते इति। तद्वत् यत्र कर्मकारके कर्तृत्वमारोप्य व्यवहारः क्रियते स च प्रयोगः कर्मकर्तरिप्रयोगः इत्यभिधीयते। तत्र कर्मवत् कर्मणा तुल्यक्रियः इति एकेन सूत्रेण कर्मवद्भावः अतिदिश्यते। तत्र अतिदेशपक्षे शास्त्रकाराणां द्वौ पक्षौ स्तः शास्त्रातिदेशपक्ष इति कार्यातिदेशपक्ष इति। कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रम् अतिदेशं कुर्वत् किम् अतिदेशयति इत्युक्ते सूत्राणि अतिदेशयति। कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रे शास्त्राणि अतिदेशयति, अर्थात् वस्तुतः कर्मकारकस्य कर्मणि प्रयोगे यानि यानि शास्त्राणि प्रवर्तन्ते तानि तानि शास्त्राणि अत्र कर्तव्यानि। तेन भावकर्मणोः इति सूत्रेण विहितः यक्प्रत्ययः अनन्तरम् आत्मनेपदम् इत्तत्तत् विधायकशास्त्राणि अतिदिश्यन्ते तेन सूत्रेण। इदं शास्त्रातिदेशपक्षः, अर्थात् अतिदेशसूत्रं किं करोति इत्युक्ते कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन वस्तुतः अन्यस्य कारकस्य कर्तृत्वमारोप्य कर्तृप्रयोगः इति स्वीकारेपि कर्मणः यानि यानि शास्त्राणि प्रवर्तन्ते तानि तानि शास्त्राणि प्रकृते कर्मकर्तृविषयेऽपि प्रवर्तन्ते। अतः तत्तत् शास्त्राण्यत्र प्रवर्त्य तत्तत् कार्यं तानि तानि शास्त्राणि साधयन्ति। अयं शास्त्रातिदेशपक्ष इत्युच्यते। कार्यातिदेशपक्षः इत्युक्ते कर्मवत् कर्मणा तुल्यक्रिय इति अतिदेशसूत्रमेव साक्षात् कार्याणि आरोपयति। कर्मकर्तरि वस्तुतः कर्म तावत् कर्ता सम्पन्नम्, एवञ्च इदानीं कर्मकारकं तावत् कर्तृकारकं सम्पन्नं चेदपि तादृशकर्मकर्तरि कर्मगतकार्याणां साक्षादतिदेशः इदमेव सूत्रं करोति। अयं कार्यातिदेशपक्षः इति शास्त्रे व्यवस्थिति वर्तते। प्रकृते अस्माकं व्याख्याकर्ता कथम् अमुं ग्रन्थं व्याख्याति इत्युक्ते कर्मवत् स्यात् इत्यस्य कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रं स्यात् इति सूत्रमत्र प्रवर्तते। यतः उत्पत्तिरूप फलसहित यत्नार्थकत्व स्वीकारादेव कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रमत्र प्रवर्तते इति कथनं शास्त्रातिदेशपक्षमादाय तत्र प्रमाणं किं प्रदर्शयति इत्युक्ते अतएव अग्रे मूलकारेण कौण्डभट्टेन कर्मवत् स्यादिति प्रतीकमुद्धृत्य कर्मवदिति पदेन कर्मवत् कर्मणा तुल्यक्रिय इति
सूत्रम् उपलक्ष्यते इति व्याख्या कृता। तेन किम् अभिप्रेतमस्ति इत्युक्ते क्रीधातोः उत्पत्तिरूपफलसहितयत्नार्थकत्वस्वीकारे एव कर्मवत्कर्मणातुल्यक्रियेति शास्त्रं तत्र प्रवर्तते इति शास्त्रादिदेशपक्षे व्यवहारः कर्मवत् स्यात् इति अन्वयः कर्तव्यः। यदि कार्यादिदेशपक्षं भवन्तः स्वीकुर्वन्ति चेत् तदा यगाद्यपि साक्षात्तेन सूत्रेण यगादिकार्याणि भवितुमर्हन्ति इति शास्त्रादिपक्षे सूत्राणाम् एवं कार्यादिपक्षे साक्षात् कार्याणां च सिद्धिर्भवतीत्यभिप्रायेण व्याख्याता तावत् स्वकीय प्रतिभां प्रदर्शयति। भवतु व्याख्या विशेषः यः कश्चन भवति। इदानीम् अस्माकम् अयं व्याख्याता सम्यक् व्याख्यातवान् वा नो चेत् अयं व्याख्याता सम्यक् व्याख्यातवान् वा इत्यत्र आग्रहः नास्ति। अस्माकम् अपेक्षितः विषयः कः इत्युक्ते ग्रन्थकारिकाकर्ता किं प्रतिजानीते यतः उत्पत्तिरूपफलसहित यत्नार्थकत्वस्वीकारे एव कर्मवत्कर्मणातुल्यक्रियेति शास्त्रं वा नो चेत् यगादि कार्याणि वा अतिदेष्टुं शक्यन्ते इति प्रतिजानीते। तत् कुतः? उत्पत्तिफलसहित यत्नार्थकत्वस्वीकारे एव इदं सूत्रं तेन अतिदिश्यमानं कार्यं च प्रवर्तते इति अयं कुतः प्रतिजानीते इत्युक्ते अस्ति तत्र रहस्यम्। इदानीं पश्यन्तु, मया कर्मकर्तरिप्रयोगः इत्यस्य ईषद् उपपादनं कृतं। किमिति कृतं? यत्र किञ्चित् सौकर्य अतिशयद्योतनाय, यत्र कुत्रचित् सौकर्य अतिशयद्योतनाय अन्यस्यैव कारकस्य कर्तृत्वरूपो धर्मः आरोप्यते। यथा लौकिके प्रयोगेपि तण्डुलं पाकक्रियायां वस्तुतः कर्मकारकं चेदपि तण्डुले कश्चन अतिशय विशेषो वर्तते इति द्योतयितुं लोके अस्माभिः कथं प्रयोगः क्रियते? अरे वाह, ये तो तंडुल इतना अच्छा है कि इसको खाली कुकर में डाल दो अपने आप पक जाएगा। ऐसे एवं व्यवहारः दृश्यते अस्माकम्। एवं खलु तत्र कर्मगत कश्चन विशेषः द्योतनीयः इति हेतोः अपने आप पकता जाएगा। ऐसे कर्मण एव कर्तृत्व विवक्षा कृता। तादृश विवक्षायां सत्यां संस्कृते कर्मवत्कर्मणातुल्यक्रिय इति सूत्रं प्रवर्तते। तदा पच्यते बोधन स्वयमेव इति व्यवहारः दृश्यते। किन्तु किमिदं सर्वत्र एवमेव भवति वा? पच्यते इति भवति वा? सर्वेषां कारकाणां कर्तृत्वारोपे एतादृशप्रयोगः भवति वा? न। कुतः? तत्रैव पश्यन्तु, ये चाकू हाथ पर थोड़ा सा लगाओ अपने आप काट देगा। यदि अमुमेव प्रयोगम् यदि संस्कृते वयम् अनुवदामः तदा छिद्यते असिः इति प्रयोगो न भवति, असिश्छिनत्ति इत्येव प्रयोगो भवति। तर्हि कर्मवत्कर्मणातुल्यक्रिया इति सूत्रं पच्यते वोदनस्वयमेव इत्यत्र प्रवर्तते, असिश्छिनत्ति इत्यत्र तु न प्रवर्तते। कुतः इदं वैलक्षण्यम् इत्युक्ते तत्सूत्रं किं कथयति? यदा भवद्भिः कर्मस्थक्रियामादाय कर्तृगतक्रियावत् परिगण्यते तदैव कर्मवद्भावो भवति। तदा कर्मगत यक् आत्मनेपद इत्यादि सूत्राणि भवन्ति इति तत्सूत्रं कथयति। तंडुल जो है वो अपने आप पक जाएगा। जब एवं वयं व्यवहरामः तदा तण्डुलगत विक्लिति रूप व्यापारमादाय अस्माभिरेतादृश व्यवहारः सम्पाद्यते। तण्डुलः कर्मकारकं, कर्मगत विक्लद्धिः विक्लद्यमानत्वं या क्रिया वर्तते तां क्रियामादाय कर्तरि आरोपं कृत्वा कर्म कर्तृप्रयोगः सम्पाद्यते। तदा कर्मवत्कर्मणातुल्यक्रिया इति सूत्रं प्रवर्तते। असिश्छिनप्ति इत्यत्र यत् कर्तनं यच्छेदनं यद्वर्तते तत् कर्मगतक्रियामादाय तादृश व्यवहारं नैव कुर्मः, अपि तु कारणभूत असिगत
छेदनरूपव्यवहारमादाय तादृशं प्रयोगं वयं कुर्मः तस्मात् तत्र कर्मवद्भावः नैव प्रवर्तते। एवञ्च सारः कः इत्युक्ते कर्मवत्कर्मणा तुल्यक्रियः इति अतिदेशसूत्रं यदि प्रवर्तनीयं तेन अतिदेशसूत्रेण यगात्मनेपदादि कार्याणि यदि साधनीयानि तर्हि का क्रिया अपेक्षते इत्युक्ते कर्मगतक्रिया अपेक्षते। कर्मकारकगतक्रियामादाय तादृशक्रियां यदि कर्तृगतक्रियावद् आरोपं कुर्मः तदा यगादिकं कृत्वा पच्यते वोदनस्वयमेव इति व्यवहारः अस्माभिः साधयितुं शक्यते। यदि भवान् क्रीधातोः यत्नरूपामात्रमर्थः इति कथयति चेत् तर्हि पूर्वोक्तवत् सकर्मकत्वम् उपपादयितुं न शक्यते। तर्हि कर्मकारकमेव नास्ति चेत् तर्हि कर्मगतक्रियामादाय कर्तरि आरोपं कृत्वा कर्मवद्भावः अतिदेष्टुं शक्यते इति कथं वक्तुं शक्यते? तस्मात् तन्न। यदि अस्मदुक्तरीत्या किन्तु उत्पादनमेव उत्पत्तिरूपफलसहित यत्नः अर्थः इति उच्यते चेत् यथा पचतीत्यत्र विक्लित्यनुकूलरूपयत्नार्थस्य उक्तत्वात् यत्नरूपः व्यापारः कर्तरि अस्ति, विक्लितिरूपव्यापारः कर्मगततण्डुले वर्तते। तस्मात् कर्मतण्डुलगत विक्लितिरूपव्यापारमादाय यदा वयं कर्तरि आरोपं कुर्मः तदा कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रेण कर्मवद्भावः प्रवृत्तः। तद्वत् प्रकृतेऽपि उत्पत्तिसहितयत्नार्थकत्वस्वीकारे उत्पत्तिरूपव्यापारः कर्मरूपघटगतव्यापारः तादृशव्यापारं यदा वयं कर्तरि आरोपं कुर्मः तदा कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रं वा यगादिकं वा प्रवर्तते। पच्यते वोदनस्वयमेवेतिवत् क्रियते घटस्वयमेव इति कर्मकर्तरि प्रयोगः साधु संगच्छते। नो चेत् सकर्मकत्व अनापत्तौ तर्हि सकर्मकत्व अनापत्तौ तर्हि कर्मापि न स्यात्। तर्हि कर्मापि न स्यात् इति कारणतः कर्मस्था काचन क्रियापि न स्यात्। कर्मस्थक्रिया नास्ति चेत् तर्हि कर्मस्थक्रियामादाय कर्मवत् कर्मणा तुल्यक्रियः कर्मगतक्रिया तुल्यक्रिया यदा कर्ता भवति तदा कर्मवद्भावः इत्युक्तत्वात् प्रकृते कर्मवद्भावः वक्तुं न शक्यते। तर्हि पच्यते वोदनस्वयमेवेतिवत् क्रियते घटस्वयमेवेति प्रयोगो न स्यात्। तमेव अभिप्रायं मनसि निधाय कथयति किन्तुत्पादनमेवातः कर्मवत् स्याद्यगाद्यपि कर्मकर्तरि। उत्पादनमेव अतः अतः नाम यतः उत्पत्तिसहितयत्नार्थकत्वस्वीकारः तस्मादेव कर्मवत् स्यात्। कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रं स्यात्, सूत्रं प्रवर्तते। अथवा कार्याभिदेशपक्षे यगाद्यपि साक्षात् कर्मवत् सूत्रेण यगादिकार्याणि वा अतिदेष्टुं शक्यन्ते। कुत्र? कर्मकर्तरि कर्मकर्तरि प्रयोगे। अन्यथा यदि भवान् सकर्मकत्वं नाङ्गीकरोति, फलसहित यत्नार्थ उत्पत्तिरूप फलसहित यत्नार्थकत्वं नाङ्गीकरोति तदा अन्यथा तु न भवेत्। तद्दृशेरिव दृशधातोः यथा पच्यते वोदनस्वयमेव क्रियते घटस्वयमेवेतिवत् दृश्यते घटस्वयमेव इति प्रयोगो नास्ति। कुतः इत्युक्ते तत्र कर्मगतक्रिया अस्माभिः उपपादयितुं नैव शक्यते इति कारणतः दृशेः यथा दृश्यते घटस्वयमेवेति प्रयोगो नास्ति कर्मकर्तरि, तद्वत् क्रीधातोरपि क्रियते घटस्वयमेवेति कर्मकर्तरि प्रयोगो न स्यात् इति कारिकाय अभिप्रायः। एतमेव अभिप्रायं सम्पूर्णं तत्र मूले प्रकटयति। मूलपङ्क्तिं पठामि। उत्पादनम् उत्पत्तिरूपफलसहितं यत्नादि क्रियर्थ इत्यर्थः फलस्य वाच्यत्वे
युक्त्यन्तरमाह अत एवेति। पश्यन्तु, युक्त्यन्तरं नाम सकर्मकत्वं न स्यादिति एका युक्तिः, पूर्वतनकारिकायाम् उक्तम्। अपरा युक्तिः का इत्युक्ते सकर्मकत्वस्वीकारस्य अपरोऽपि लाभो वर्तते इति, अतः कर्मवत् स्याद्यगाद्यपि इति युक्त्यन्तरं कथति। यतः क्रियः यत्नमात्रमर्थो नेष्यते अतः कर्मवत् स्यादिति इति पदेन कर्मवत्कर्मणा तुल्यक्रियते सूत्रं लक्ष्यते। अमुमेव अभिप्रायं स्पष्टयति। अयि भो, उत्पत्तिरूप फलसहित यत्न स्वीकारे एव कर्मवत्कर्मणा तुल्यक्रियते सूत्रं प्रवर्तते अथवा यगाद्यपि प्रवर्तते, नियम एव कुतः इति प्रश्ने तं प्रश्नम् उत्तरयितुं कर्मवद्भावः वस्तुतः कुत्र प्रवर्तते इति स्पष्टयति। अयमर्थः यतः एव अस्य उत्पादनार्थकता, अतः पच्यते वोदन स्वयमेवेतिवत् क्रियते घटः स्वयमेवेति यगादयो उपपद्यन्ते। कुतः? कर्मवत्कर्मणा तुल्यक्रियः किं कथयति? कर्मगतक्रियातौल्ये सति कर्मवद्भावः प्रवर्तते इति कथयति। यदि फलसहित यत्नार्थकत्वस्वीकारे एव उत्पत्तिरूप क्रिया कर्मकारकगता इति वक्तुं शक्यते, कर्मकारकगत उत्पत्तिक्रियातौल्यमादाय कर्मवद्भाव उपपादयितुं शक्यते। तत् स्पष्टयति। पश्यन्तु, अन्यथा यदि उत्पत्तिसहित यत्नार्थकत्वम् अस्वीकृत्य केवल यत्नमात्रार्थकत्वस्वीकारे अयञ्च यत्नः कर्मगतः नास्ति। यत्नस्तु क्रिया स्वीकुर्मः, किन्तु कर्मगतक्रिया नास्ति, अपितु चेतन देवदत्तादिगत क्रिया भवति। तत्क्रियातौल्यमादाय यदा व्यवहारः क्रियते तदा कर्मवद्भावो न भवति। किङ्गतक्रियातौल्यमादाय व्यवहारे कृते सति कर्मवद्भावः कर्मकारकगतक्रियामादाय। तर्हि अत्र तावत् यत्नमात्रार्थकत्वे यत्नस्तावत् पुरुषनिष्ठः कर्मकारकनिष्ठस्तु नास्ति, तस्मात् धातोः कर्मगतक्रियावाचकत्वमेव नास्ति इति कारणतः कर्मवद्भावो न स्यात्। अन्यथा यत्नस्य कर्मनिष्ठत्वाभावात् तन्न स्यात्। यथा दृश्यते घटः इत्यत्र दृश्यते घटः स्वयमेवेति प्रयोगो नास्ति। कुतः इत्युक्ते तत्र योऽयं व्यापारः प्रतीयते सः कर्तृनिष्ठतयैव प्रतीयते, कर्मनिष्ठतया तावत् कोऽपि व्यापारः नैव प्रतीयते। तस्मात् कर्मगतक्रियाया अभावात् कर्मस्थक्रियातौल्यम् उपपादयितुं न शक्यते इति हेतोः दृश्यते घटः स्वयमेव इति यथा कर्मकर्तरि प्रयोगो नास्ति, तुल्या रीत्या अत्रापि क्रियते घटः स्वयमेवेति प्रयोगो न स्यात्। एवं ज्ञायते घटः स्वयमेव इति व्यवहारे सोऽपि न भवति, सोऽपि न भवति। दृश्यते घटः स्वयमेवेतिवत् ज्ञायते घटः स्वयमेवेति सोऽपि न भवति। इदानीं कुतः ज्ञायते घटः स्वयमेवेति वा दृश्यते घटः स्वयमेवेति वा कुतो न भवति इत्युक्ते मया इदानीं कारणमुक्तं। तत्र कर्मगत काचन क्रिया अस्माभिरुपपादयितुं न शक्यते इति। झटिति सः पूर्वपक्षी अस्माकं कंठं गृह्णाति, तथा ग्रहणे तस्य भ्रमः कः इत्युक्ते मया एतावत्पर्यन्तं यत् व्याख्यातं तेन व्याख्यानेनापि भवताम् अयं भ्रमः अवश्यं भवतामपि स्यात् पूर्वपक्षीवत्। कः भ्रमः इत्युक्ते अयि भोः उत्पत्तिरूप फलसहित यत्नार्थस्वीकारे अयं धातुः सकर्मको भवति, तदा कर्म किंचित् भवति। कर्मणः कश्चन व्यापारः उत्पत्तिरूप व्यापारः अर्थः इति वक्तुं शक्यते। कर्मगतक्रियातौल्यमादाय कर्मकर्तृप्रयोग उपपादयितुं शक्यते। यथा पचति इत्यत्र
विक्लितिरूपफलसहितव्यापारार्थकत्वे विक्लितिरूपफलमेव कर्मकारकगतव्यापारः तस्मात् तत्तौल्यमादाय कर्मवद्भावः। एवमेव क्रीधातोः उत्पत्तिसहितव्यापारार्थकत्वे उत्पत्तिरूपफलमेव कर्मगतव्यापारः तस्मात् तत्तौल्यमादाय कर्मकर्तरि प्रयोगः इत्युच्यते। तर्हि जानाति पश्यति इदं सर्वमपि सकर्मकमेव खलु। सकर्मकधातुश्चेदवश्यं तत्रापि फलसहितव्यापारार्थकत्वं भवत्येव। फलसहितव्यापारार्थकत्वाभावे तेषां सकर्मकत्वम् उपपादयितुमपि न शक्यते इत्येव एतावत्पर्यन्तं भवतापि वादः कृतः। तर्हि जानाति पश्यति अनयोरपि सकर्मकत्वात् तत्रापि अवश्यं किञ्चित् फलसहितव्यापारार्थकत्वं वक्तव्यं, नो चेत् स्वार्थफलविधिकरणव्यापारवाचित्वरूपसकर्मकत्वं तत्रापि नैव घटेत। भवतु तत्रापि अस्माभिः सकर्मकत्व उपपादनाय किञ्चित् फलसहितव्यापारार्थकत्वं स्वीक्रियते इति चेत् तर्हि यथा क्रीधातु विषये पचधातु विषये विक्लितिः उत्पत्ति रूप फलमेव तत्र कर्मगतव्यापार इत्यादाय तद्व्यापारतौल्यमादाय भवता कर्मवद्भावः उपपादितः। तर्हि जानाति पश्यति इत्यत्रापि यत् फलमस्ति तच्च फलं कर्मगतव्यापारः इति वक्तुं शक्यते। यथा जानाति पश्यति इत्युक्ते विषयावच्छिन्न आवरणभङ्गानुकूलव्यापारार्थकत्वं वक्तव्यम्। तर्हि आवरणभङ्गः वा अथवा आवरणं वा यत् फलमस्ति तद् विषयगतं वर्तते। तादृशविषयगतव्यापारतौल्यमादाय ज्ञायते घटस्वयमेव अथवा दृश्यते घटस्वयमेव कुतो न स्यात् इति भ्रमः अस्माकं समेषां भवति। कुतः? एतावत्पर्यन्तमपि अस्माभिः तथैव उपपादनं कृतं। क्रीधातोः उत्पत्तिफलसहितव्यापारार्थकत्वस्वीकारादेव सकर्मकत्व उपपादनादेव तर्हि क्रियते घटस्वयमेव पच्यते वोदनस्वयमेव इति कर्मकर्तरिप्रयोगः उपपद्यते इति। एवं श्रुतवतः पुरुषस्य अवश्यमेवं भ्रमो भवति। तर्हि यत्र यत्र फलसहितव्यापारार्थकत्वस्वीकारः यत्र यत्र सकर्मकत्वस्वीकारः तत्र अवश्यं फलरूप अर्थमेव व्यापारवत् परिगणय्य तच्च फलं सर्वदा कर्मकारके भवति इति कारणतः सर्वत्रापि कर्मवद्भावः भवेदेव। तत् कथं भवान् दृश्यते घटस्वयमेवेत्यत्र न भवति इति प्रतिपादयति इति प्रश्नः स्यात्। अतः तां शङ्कां निवर्तयितुं भोः अस्माभिः उत्पत्तिफलसहितयत्नार्थकत्वस्वीकारात् सकर्मकत्वं घटते क्रीधातोः कर्मवद्भावश्च घटते क्रीधातोरित्येव उपपादितं, न तु उत्पत्तिसहितफलरूपयत्नार्थकत्वस्वीकारात् सकर्मकत्वं सकर्मकत्वात् कर्मवद्भावः इत्येवं कार्यकारणभावः इति न भ्रमितव्यम्। फलसहितयत्नार्थकत्वस्वीकारात् सकर्मकत्वं घटते एवं कर्मवद्भावोऽपि घटते इत्येव तात्पर्यं, न तु तयोर्मध्ये प्रयोज्यप्रयोजकभावः वर्तते इति न भ्रमितव्यं। सकर्मकत्वसत्त्वमात्रेण कर्मकारकं भवति, तस्मात् कर्मस्था काचन क्रिया भवति, तावन्मात्रेण कर्मवद्भावो भवति इति न भ्रमितव्यं। तत्र कर्मवद्भावस्य कश्चन प्रयोजको वर्तते। सः प्रयोजको धर्मः कः इति अनन्तरकारिकायां वयं निरूपयामः इति अग्रिमकारिकां प्रति इदमेव अवतरणवत् उपपादयति। किम् अवतरणमित्युक्ते यतः क्रीधातोः फलसहितयत्नार्थकत्वस्वीकारात् सकर्मकत्वं तस्माच्च कर्मकारकं सम्पन्नं कर्मगतक्रिया च सम्पन्ना अतः कर्मवद्भावः। तर्हि
जानाति पश्यति इत्यादि धातूनामपि विषयावच्छिन्न आवरण भंगानुकूल व्यापारार्थकत्व स्वीकारात् तत्रापि किंचित् फलमस्ति तच्च फलं कर्मगतं तर्हि कर्मवद्भावः कुतो न इति प्रश्नः स्यात् तन्न कर्मवद्भावः तत् कुत्र कुत्र भवति इति नियमः कृतः। कः सः नियमः इत्युक्ते कर्म कारकं तावत् त्रिधा भवति प्राप्यं निर्वर्त्यं विकार्यं चेति त्रिधा कर्मवद्भावः भवति। त्रिधा कर्मवद्भावः निर्वर्त्यं नाम किम् इत्युक्ते तण्डुलान् निर्वर्तयति तण्डुलान् ओदनं पचति इत्युक्ते तण्डुलानां पाककरणेन तस्य निर्वृत्तिर्जायते ओदनस्य निवृत्ति ओदनं पचति ओदनस्य निर्वृत्तिर्जायते निष्पत्तिर्जायते तादृशं कर्म निर्वर्त्यं कर्म इत्युच्यते। विकार्यं कर्म इत्युक्ते सुवर्णं कुण्डलं करोति सुवर्णं मूलभूतं वस्तु वर्तते तस्य कुण्डलं करोति इति कथनेन मूलभूतं वस्तु रूपान्तरेण विकारं प्राप्तवत् तादृशं कर्म विकार्यं कर्म इत्युच्यते। निर्वर्त्यकर्मेव विकार्यकर्मेव अस्माभिः कश्चन विशेषः गम्यते। तण्डुलान् ओदनं पचति इत्युक्ते तण्डुलः निष्पन्नः क्रियाकरणोत्तरं तण्डुले किञ्चित् शैथल्यं सम्पन्नं तस्मादेव ओदनः सम्पन्नः इत्यस्माभिरुच्यते। तस्मात् क्रियाकरणात् प्राक् सः अत्यन्तं कठिनः आसीत् क्रियोत्तरं शैथिल्यं प्राप्य मृदुजातम्। एवञ्च क्रियाकृत विशेषः कश्चन निर्वर्त्यकर्मणि दृश्यते। एवमेव विकार्यकर्मण्यपि विकार्यकर्मणि पूर्वं सुवर्णमासीत् तद् अन्याकारेण आसीत् इदानीं कुण्डलानां करणेन तत्र विकारः कश्चन विकारः प्राप्तः रूपान्तरं प्राप्तं तत् क्रियाकरणात् प्राक् अन्यस्मिन् आकारे क्रियोत्तरम् अन्यादृश आकारेति क्रियाकृतः कश्चन विशेषः तत्र अस्माभिर्गम्यते। तस्मात् तत् निर्वर्त्यं विकार्यमिति द्विधा यत् कर्मकारकमस्ति तत्र क्रियाकृतः कश्चन विशेषो गम्यते। कर्मवत् कर्मणा तुल्यक्रिय इति सूत्रे कर्मगत क्रियामादाय कर्मवद्भावः कर्तव्यः इत्युक्ते निर्वर्त्यकर्म विकार्यकर्म एव ग्राह्यम्। एतदतिरिच्य तृतीयं कर्मकारकं किञ्चित् वर्तते प्राप्यं कर्म इति। तत्र कोऽपि विशेषः नैव गम्यते। क्रियायां कृतायाम् अकृतायां वा कोऽपि विशेषः नैव गम्यते। यथा पुरतः कश्चन घटो वर्तते तं घटं वयं नैरन्तर्येण पश्यन्त एव स्मः। अयं घटः अस्माभिर्ज्ञायते एव ज्ञात एव घटः किन्तु ज्ञानमात्रेण घटे कोऽपि कश्चन विशेषः अस्माभिर्नानुभूयते। अस्माकं ज्ञानं जायते किन्तु घटे कोऽपि विशेषः सम्पन्नो वा यथा तण्डुलः मृदुसम्पन्नः एवं सुवर्णं तावत् अन्याकारेण परिणितं तद्वत् अस्माकं दर्शनमात्रेण घटे कोऽपि विशेषः नैव अनुभूयते इति कारणतः तत् कर्म प्राप्यं कर्म इत्युच्यते। तादृश प्राप्य कर्मगत क्रियामादाय कर्मवद्भावः नैव इष्यते। अतः क्रीधातुः पचधातुः उभौ सकर्मकौ ज्ञाधातुः दृशिधातुः एतावपि सकर्मकौ किन्तु क्रीधातोः दृशिधातोश्च पचधातोश्च कर्म यद्वर्तते तद् निर्वर्त्यं वा स्यात् विकार्यं वा स्यात्। ज्ञाधातोः दृशिधातोः यत् कर्मकारकं वर्तते तत्तु केवलं प्राप्यकर्म एव स्यात्। तद्गतक्रियामादाय तावदस्माभिः कर्मवद्भावः कर्तुं न शक्यते।
अतः ज्ञायते घटस्वयमेवेति वा दृश्यते घटस्वयमेवेति वा प्रयोगो नैव भवति इति शंका समाधान व्याजेन उत्तरकारिकां व्याख्याति पश्यन्तु नन्वेवम् आचार्याः एवं आम् तर्हि विद्यते काष्ठं स्वयमेव इति प्रयोगः शक्यते वा? नैव नैव शक्यते। यथा पच्यते ओदनः स्वयमेव तथैव विद्यते काष्ठं स्वयमेव न विद्यते इत्यस्य कः अर्थः विप्रतदुच्यतां प्रथमं। भेदनी क्रिया तत्रैव काष्ठे उत्पद्यते यथा पाकक्रिया ओदने भिद्यते वा भिद्यते वा विद्यते वा भिद्यते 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 वक्तुं शक्यते तद् वक्तुं शक्यते। काष्ठानाम् अत्यन्तं मार्दवे सति तदा भवद्भिर्वक्तुं शक्यते भिद्यते काष्ठस्वयमेव। अस्तु धन्यवादः। परशोः केवलम् एकप्रक्षेपमात्रेण काष्ठस्वयमेव भिद्यते इति वक्तुं शक्यते। ओम साधु। नन्वेवं क्रियादेरिव नन्वेवं नाम एवं फलसहित यत्नार्थकत्व स्वीकारेण सकर्मकत्व उपपादनेन कर्मवद्भाव स्वीकारे क्रियादेरिव जानातीत्यादेरपि किंचित् फलसहित यत्नार्थकत्वमेव वयं स्वीकुर्मः विषयावच्छिन्न आवरण भंगादि फलवाचित्वम् आवश्यकम्। अन्यथा यदि तत्र फलं नास्ति चेत् तर्हि स्वार्थ फल व्यधिकरण व्यापार वाचित्व रूप सकर्मकत्वं तत्राप्युपपादयितुं न शक्यते। तस्मात् अवश्यं तत् स्वीकर्तव्यम् अन्यथा सकर्मकत्व अनापत्तेः। एवञ्च क्रीधातुरपि सकर्मकः पचधातुरपि सकर्मकः तयोः कर्मवद्भावः अस्य तु न इति वैलक्षण्यं कुतः इति पृच्छति। तथा च ज्ञायते घटस्वयमेवेति किं न स्यात् एवं ग्रामो गम्यते स्वयमेवेत्याद्यपि इत्याशंका मनसि कृत्वा आह निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः। तत् उपपादयति ईप्सितं कर्म त्रिविधं निर्वर्त्यं विकार्यं प्राप्यं चेति तत्र आद्ययोः कर्मवद्भावः न अंत्ये निर्वर्त्ये विकार्ये च कर्मवद्भावः भवति प्राप्ये तु नैव भवति। किं वैलक्षण्यम् उभयोः? इदमेव वैलक्षण्यं निर्वर्त्ये विकार्ये च कश्चन क्रियाकृत विशेषः अवगम्यते प्राप्ये तु नावगम्यते। प्राप्यत्वं च क्रियाकृत विशेष अनुपलभ्यमानत्वं क्रियायां सत्यामपि तत् कर्मणि कोऽपि विशेषः नैवानुभूयते इति सुबर्थ निर्णये वक्ष्यते। न ह्ययं घटः केनचित् दृष्टः ग्रामोऽयं केनचित् गत इति शक्यं कर्मदर्शनेनावगन्तुम्। केवलं कर्मकारकस्य दर्शनमात्रेण अयं घटः केनचित् दृष्ट इति वा अयं गतः ग्रामः केनचित् गत इति वा अस्माभिरवगन्तुं नैव शक्यते। तण्डुले तथा नास्ति। पक्वं तण्डुलं वीक्ष्य ओ केनचिदत्र पाककार्यं कृतमस्ति इत्यस्माभिर्वक्तुं शक्यते। घटं दृष्ट्वा पूर्वम् अदृष्टः घटः इदानीम् आगतः तर्हि अवश्यमत्र कश्चन कुलालः अत्र घटं कृतवान् इति क्रीधातु क्रियामादाय तत्र कर्मणि कर्मदर्शनेन क्रियाविशेष अस्माभिरनुमातुं शक्यते। किं घटः दृष्टश्चेत् तावन्मात्रेण अयं घटः केनचित् दृष्टः इति घटदर्शनेन अस्माभिरनुमातुं न शक्यते। अन्येन कारणेन भवद्भिरनुमातुं शक्यते चेत् सोऽयमन्यो विषयः। किन्तु कर्मदर्शनेन अस्माभिर्तदवगन्तुं न शक्यते। तत् प्राप्यं कर्म इत्युच्यते। केनचित् गत इति शक्यं कर्मदर्शनेन अवगन्तुं। निर्वर्त्यकर्मणः उदाहरणं ददाति। घटं करोति इति निर्वर्त्यं पूर्वम् अविद्यमानः घटः इदानीं निर्वृत्तः तस्मात् निर्वर्त्यं कर्म। सोमं सुनोति इति विकार्यं। सोमलतायाः अभिशवनेन तस्य विकारः रसः निष्पद्यते। एवञ्च इदं विकारं पूर्वं विद्यमाना एव इदानीं विकारान्तरं प्राप्तम्। सोमं सुनोति इति विकार्ये च तज्ज्ञातुं शक्यमिति न तत् प्राप्यं। तथा घटादेः दृश्यादो
प्राप्यकर्मत्वात् जानाति अनन्तरं पश्यति उभयं सकर्मकं चेदपि तत् कर्मकारकं यद्वर्तते तत् प्राप्यं कर्म न तु निर्वर्त्यं विकार्यं तस्मात् हेतोः तत्र कर्मवद्भावो नास्ति एवं न भ्रमितव्यं सकर्मकत्व उपपादनमात्रेण कर्मवद्भावो भवति इति न भ्रमितव्यं तस्मात् पूर्वतनकारिकायामपि किन्तूत्पादनमेव अतः कर्मवत्याद्यगादपि इत्यस्य फलसहितयत्नार्थकत्वस्वीकारे कर्मवद्भावो भवति इत्यस्य सकर्मकत्वादेव कर्मवद्भावः इति न भ्रमितव्यम् उत्पत्तिसहितयत्नार्थकत्वस्वीकारे तत् कर्म किञ्चित् भवति कर्मगतक्रिया काचन भवति तत्रापि कर्म तत् प्राप्यं न भवति तस्मात् कर्मवद्भावः इत्येव अस्माकम् अभिप्रायः न तु सकर्मकत्व प्रतिपादनमात्रेण सर्वत्र कर्मवद्भावः भवति इति अस्माकम् आग्रहो नास्ति इति अयं विचारः अवान्तरविचारः मूलविचारः कः मया पूर्वमेव उक्तम् उत्तरार्धं पूर्वतनकारिकायाम् उत्तरार्धम् अग्रिमकारिकाञ्च धातोः फलवाचित्वसाधनपरतया व्याख्यातीति एवञ्च कर्मणः त्रैविध्यं कुत्र कर्मवद्भावो भवति इति विचारः प्रासङ्गिकः किन्तु प्रधानः विचारः कः न हि क्रियोकर्मकतापत्तिर्न हि यत्नोऽर्थयिष्यते किन्तु उत्पादनमेव इत्यादि सर्वमपि किं प्रतिपादयति धातोः केवलव्यापारवाचित्वं न अपि तु फलसहितव्यापारवाचित्वम् अवश्यम् अभ्युपेयमिति निरूपणे एव तात्पर्यमिति पूर्वमेव प्रतिपादितत्वात् मध्ये अवान्तर प्रश्नं समाधाय पुनः फलवाचित्वं साधयितुं युक्त्यन्तरं मूल ग्रन्थकर्ता कथयति कः कौण्डभट्टः पश्यन्तु धातूनां फलावाचकत्वे त्यजिगम्योः पर्यायतापत्तिः स्यात् इदं च दूषणं नवीन नैयायिकैरपि दत्तमेव दूषणं त्यजधातोः कश्चन व्यापारोऽर्थः गमधातोरपि कश्चन व्यापारोऽर्थः उभाभ्यामपि जायमानं फलं किम् इति चेत् पूर्वदेशविभागः उत्तरदेशसंयोगश्च काशीं त्यजति पुरुषः इत्युक्ते पादप्रक्षेपरूपव्यापारः समानः काशीं त्यजतीति कथनेन काशीतः विभागः सम्पद्यते उत्तरत्र संयोगश्च सम्पद्यते एवञ्च फलं समानं तद्वाचकः व्यापारः पादप्रक्षेपरूपव्यापारः समानः एवं काशीं त्यक्त्वा प्रयागं गच्छति यदा वयं प्रयोगं कुर्मः तदा प्रयागं प्रति गमनमित्युक्ते पादप्रक्षेपरूपव्यापारेव तत्राप्यर्थः फलं समानं काशीं परित्यज्य काशीतः विभागं सम्पादयति प्रयागसंयोगं सम्पादयति एवं व्यापारः एवञ्च त्यजति इत्यपि काशी विभागं प्रयागसंयोगं च सम्पादयति गच्छति इत्यपि काशी विभागं प्रयागसंयोगं च सम्पादयति व्यापारः उभयोः समानः पादप्रक्षेपरूपव्यापारः समानः तर्हि काशीं त्यजतीति प्रयोक्तव्ये काशीं गच्छति इति प्रयोगः स्यात् प्रयागं गच्छति इति प्रयोक्तव्ये प्रयागं त्यजति इति प्रयोगः स्यात् उभयोः साङ्कर्येण प्रयोगः कर्तव्यः स्यात् यदि फलवाचित्वमपि स्वीकारे धातुना पूर्वदेशविभागः उत्तरदेशसंयोगः अनेन पादप्रक्षेपरूपव्यापारेण उभयं जन्यते इति समानं चेदपि धातुना उच्यमानं फलं किम् इति चेत् त्यजधातुना पूर्वदेशविभागरूपफलसहित पादप्रक्षेपरूपव्यापारः उच्यते गमधातुना उत्तरदेशसंयोगरूपफलसहित पादप्रक्षेपरूपव्यापारः उच्यते एवं फलांशे वैलक्षण्यमादाय धातोरपि वैलक्षण्यमुपादयितुं शक्यते तस्मात् संकरेण प्रयोगो नास्ति इति आपत्तिः वारयितुं शक्यते तस्मात् अवश्यं धातोः
फलवाचित्वमपि स्वीकर्तव्यम् इत्यभिप्रायः। धातूनां फलावाचकत्वे त्यजि गम्योः पर्यायतापत्तिः क्रियावाचकत्वाविशेषात् फलस्य उपलक्षणत्वेपि एकक्रियाया एव पूर्वदेशविभाग उत्तरदेशसंयोगजनकत्वात् उक्तदोषतादवस्थ्यमित्यपि वदन्ति। अयि भोः, तथा नास्ति। फलम् अवश्यं वाच्यमित्येव कुतः अङ्गीकर्तव्यम्? किञ्चित् फलम् अवाच्यं चेदपि उपलक्षणतया, यथा काकवद्देवदत्तगृहमिति वयं कथयामः, काकः तत्र अविद्यमानश्चेदपि इतरव्यावृत्तिं सम्पादयति, तद्वत् प्रकृते फलं धातुना अवाच्यं चेदपि धात्वोर्मध्ये परस्परं व्यावृत्तिं सम्पादयति, वैलक्षण्यं सम्पादयति इति कुतो न वक्तुं शक्यते इति चेत् सत्यं तद्वक्तुं शक्यते। कदा? यदि त्यज धातुना उच्यमान व्यापारेण जन्यं फलम् अन्यादृशं, गमधातुना उच्यमान व्यापारेण जन्यं फलम् अन्यादृशं, तदा एतत् फलवाचक व्यापारः यदा भवति तदा त्यज धातुः प्रयोक्तव्यः। एतत् फलजनक व्यापारवाचकः यदा भवति तदा गमधातुः प्रयोक्तव्यः इति वैलक्षण्यं तदा सम्पादयितुं शक्यते। किन्तु प्रकृते तत्तु नास्ति। उभाभ्यामपि व्यापाराभ्यां जायमानं फलं समानं। गच्छति इत्युक्तेपि पादप्रक्षेपः, त्यजति इत्युक्तेपि पादप्रक्षेपः। उभाभ्यामपि व्यापाराभ्यां पूर्वदेशविभागरूपफलम् उत्तरदेशसंयोगरूपफलं च समानं जायते इति कृत्वा कथम् उपलक्षणं स्वीकृत्यापि वैलक्षण्यं सम्पादयितुं शक्यते? तस्मात् तन्न अवश्यम् इदमेव फलं तद्धातुना वाच्यम्, इदमेव फलं तद्धातुना वाच्यमिति वाच्यकोटौ फलस्य अन्तर्भावं विना इदं वैलक्षण्यम् उपपादयितुं नैव शक्यते इति कारणतः अवश्यं धातोः फलवाचित्वं स्वीकर्तव्यमेव। तस्मात् आवश्यकं सकर्मकानां फलवाचकत्वम्, अकर्मकानां तु तन्निर्विवादमेव। अकर्मकानां स्पष्टं धातु निर्देशे वर्तते। भू सत्तायां सत्तारूप फलमेव तत्र फलस्यैव निर्देशः कृतः अस्ति। एतावन्मात्रेण अकर्मक धातु विषये केवलं फलमात्रमर्थः वैयाकरणैः स्वीकृतः इति न भ्रमितव्यम्। इदम् एकं प्रमाणवत् प्रदर्शयति तावदेव। फलम् अकर्मकानां विषये तु सुतरां सिद्ध्यति। कथम् इत्युक्ते धातु निर्देश संदर्भे भूसप्तायामिति सत्तारूप फलार्थे भूधातुरस्ति इति प्रतिपादनात् फलवाचित्वम् अकर्मकानां तु सुतरां सिद्ध्यत्येव। सकर्मकानां तु अस्माभिर्बहुभिर्युक्तिभिः प्रतिपादितत्वात् सिद्ध्यति। आहत्य धातुमात्रस्य फलवाचित्वं सिद्ध्यति। अकर्मकाणामपि व्यापारोऽपि उच्यते अग्रे निरूपयिष्यति। किन्तु सः प्रकृतः विचारः नास्ति इति कारणतः भूसप्तायाम् इत्यादि निर्देशाः सत्तारूपफलार्थे धातुरस्ति इति प्रतिपादयन्ति इति हेतोः अकर्मकाणां विषये फलवाचित्वम् अस्ति वा न वा इति संशयस्यैव अवकाशो नास्ति। सकर्मकाणां तु अस्माभिः महता प्रयासेन साधितमेव। एवञ्च आहत्य धातुमात्रस्य फलवाचित्वं व्यापारवाचित्वम् उभयं सेत्स्यति। तर्हि फलव्यापारयोर्धातुः इति आरम्भे अस्माभिः प्रतिज्ञातं, सा च प्रतिज्ञा अस्माभिः समर्थिता अस्ति इति भवति। अकर्मकानां तु तन्निर्विवादमेव भूसप्तायामित्याद्यनुशासनाच्च अत एव व्यर्थः पचिरिति भाष्यं संगच्छत इति दिक्। यद्यपि व्यर्थः पचिरिति वाक्यस्य कथं व्याख्या कर्तव्या इति विवादो वर्तते, तत्र भवन्तः सन्ति चेत् तद्विषये यदि केचन ज्ञातारः सन्ति चेत् तद्विषये प्रश्नः मास्तु। प्रकृत ग्रन्थ संगतिमनुरुध्य तावत् व्यर्थः पचिः इति भाष्यकृता उक्तमित्यस्य कः अभिप्रायः इत्युक्ते तत्र व्यर्थः पचिरिति पचिः धातुमात्रस्य उपलक्षणं। सर्वोऽपि धातुः द्व्यर्थः फल व्यापार उभयार्थकः। एकोऽपि धातुः फलमात्रार्थकः
अथवा कश्चन धातुः व्यापारमात्रार्थकः इति नास्ति। सर्वोऽपि धातुः द्व्यर्थः फलव्यापार उभयार्थकः इति भाष्यकृता प्रतिपादितं सङ्गच्छते। एवञ्च फलव्यापारधातुरिति प्रतिज्ञातं तत् व्यापारो भावना इति कारिकया, तदुत्तर किन्तूत्पादनमेव इति कारिकया, मध्ये उत्थापित प्रश्न समाधानपर तृतीय अन्वयासकारिकया धातुना फलं व्यापारः उभयम् उच्यते इति प्रतिज्ञातं मया प्रथमे दिने उक्तवत्, प्रथमे दिने वा द्वितीये दिने वा, द्वितीये दिने इति मन्ये उक्तवत्। इदानीम् अस्माभिः फलं व्यापारश्च अवश्य तत्र फलं तु धातोरेवार्थः इति अवश्यं प्रतिज्ञातम्। इदानीं तर्हि अस्तु फलं धात्वर्थः भवतु, पचति इत्यादिस्थलेषु व्यापारश्च अवश्यं वच्यतां, किन्तु स च व्यापारः धातुवाच्य एवेति कुतः प्रत्ययवाच्यः इति भवतु इति आक्षेपे प्रत्ययवाच्यो इति वक्तुं न शक्यते, अवश्यं धातुवाच्य इत्येव स्वीकर्तव्यम् इति तस्मात् करोतिर्धातुः स्यात् इति कारिका प्रभृति निरूपयिष्यति। तच्च निरूपणम् अन्येन विदुषा क्रियते। एतावत्पर्यन्तं मया यत् अधीतं ज्ञातं तद्भवतां पुरतः सर्वेषां समक्षम् उपस्थापयितुम् अवकाशं कल्पितवद्भ्यः मयि अत्यन्तं प्रीतिपात्राः श्री राजधरमिश्रमहोदयाः, तेभ्यः नितरां कार्तज्ञं निवेद्य विरमामि। महान् धन्यवादः। ओहो, वयं धन्याः। वस्तुतः अस्ति कश्चन प्रश्नः। प्रथमं तावत् कस्यचित् छात्रस्य कश्चन प्रश्नः स्यात्, तर्हि जिज्ञासा स्यात्, तर्हि तद् वक्तव्यं। नास्ति चेत् तर्हि अग्रे गच्छामः, है न? नास्ति? अस्तु। आचार्य वेङ्कटरमण महोदयानां यद् विलक्षणं प्रतिपदं व्याख्यानम् अस्माभिः श्रुतं, वस्तुतः सौभाग्येन एतद् व्याख्यानम् उपलभ्यते। अद्यत्वे तु तथाविधाः केचन एव अङ्गुलीगण्याः एव विद्वांसः भवन्ति यत् एतादृशं तावद् विषयम् एवं प्रतिपदं व्याख्याने ते समर्थाः भवन्ति, परञ्च तत्रापि यद् रहस्यात्मकं तत्त्वम् अस्ति तदपि सरलया भाषया व्याख्यानेन उद्बोधने ये समर्थाः भवन्ति। एतेषु अन्यतमाः अस्माकम् आचार्याः बी वेङ्कटरमण महोदयाः। तावद् ते अत्र अस्मभ्यं कृते समयः तैः दत्तः, वस्तुतः वयं धन्याः। और वेङ्कटरमण जी का मैं कितना भी आभार व्यक्त करूं ये कम है, और आप सबका ये सौभाग्य है और हम सबका ये सौभाग्य है। हालांकि हमारे लिए तो बहुत बड़ी बात थी कि संस्कृत विश्वविद्यालय में राजस्थान में हम साथ साथ सभी थे, लेकिन यहाँ के बाद भी इनकी अभ्युन्नति हमेशा हो, इस भगवान की प्रार्थना के साथ में मैं इनके लिए यही कहता रहूँगा कि जब भी कभी हम याद करें, आप इसी तरह से अपना स्नेह हम सबको दें। और मैं आपका, और तो क्या कहते हैं, जो एक नीति वाक्य है, केवल स्वागत बचो भी एव आभारं व्यक्तुं समर्थोऽस्मि, अन्यथा किमपि नास्ति। तद्भवता यद् आगत्य अस्माकं कृते तावत् एतत् ज्ञानं भवता प्रदत्तं, तदर्थं वस्तुतः वयं धन्यवादान् अहं प्रयच्छे। किंच एवं चिन्तयामि, यथा कालं भवन्तः आगच्छन्तु एवमेव छात्रान् उद्बोधयन्तु, तर्हि अस्माकं सर्वेषां सौभाग्यम् इत्येव उक्त्वा पौनः पुण्येन धन्यवादेन भवन्तं सभाजयामि। एवं च भगवन्तं प्रार्थयामि अनुदिनं ते एवं भवन्तु। मयि भवतां प्रीतिः एवमेव अनुवर्तताम् इत्यपि अहम् आशासे। नहीं साहब, बहुत बहुत धन्यवाद, बहुत बहुत आभार। और हम सबकी शुभकामना, और इसी तरह से आप अभिवृद्धि को प्राप्त करें, और इस तरह से शास्त्र से हम लोगों को जोड़े रखें आप। सबसे बड़ी बात यह है कि ये विशिष्ट व्याख्यान इसलिए रखा गया कि आप सबका जो ये विलक्षण जो व्याख्यान है और जो वस्तु तत्व है, ये हम सभी को और छात्रों को प्राप्त हो। तो ये हम बहुत लाभान्वित हुए।
और बहुत आभारी हैं आपका। और ठीक है, लेकिन बीच में कभी भी अवसर हो तो जरूर इसमें आकर के कुछ प्रश्न के माध्यम से, जिज्ञासा के माध्यम से छात्रों को और विशिष्ट ज्ञान दें। इसी निवेदन के साथ में मैं आपका बहुत बहुत आभार अभिनंदन करता हूं, और फिर अपन पुनः मिलते रहेंगे। तो इतने 2-3 दिनों तक आपका यह विशिष्ट व्याख्यान हुआ और बहुत ही उपकारक है। और विशेष हम लोगों को, मैं क्या इतना ही केवल बता सकता हूँ, एक बहुत बड़ा हम लोगों को शास्त्र पढ़ने का, बच्चों को जानने का एक अवसर मिला कि कैसे शास्त्र पढ़ा जाता है, प्रतिपद शास्त्र का व्याख्यान कैसे होता है, पंक्ति का तात्पर्य कैसे निकलता है, ये सब एक दिशा निर्देश आपसे मिला। तो मैं समझता हूँ आज के बच्चों के लिए बहुत बड़ी प्रेरणा है, और इसके लिए हम वस्तुतः कृतज्ञ हैं आपके। और आपका जितना भी आभार व्यक्त करें शब्द नहीं है मेरे पास, बहुत ही अभिभूत है हम। इसी के साथ हम आपको धन्यवाद देते हुए और इस कार्यक्रम को समाप्त करते हैं। बहुत बहुत आभार, धन्यवाद। सर्वेभ्यः सभी को प्रणाम, प्रणाम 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 प्रणाम।